श्रीस्तोत्रम् अग्निपुराणान्तर्गतम् पुष्कर उवाच राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुराश्रियः स्तुति कृता तथा राजन् जयार्थं स्तुतिमाचरेत् इंद्र उवाच नमस्ते सर्वलोकानां जननी मप्ति समभवां श्रियमुन्निन्द्रपपदाक्षिं विष्णुवक्षस्थलस्थितां त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञ विद्या महाविद्या गुह्य विद्या च शोभने आत्मविद्या च देवित्वं विमुक्ति फलदायिनी आन्वीक्षिकीत्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतदेवि पूरितम् कात्वान्यात्वामृते देवि सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगिचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्ट प्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथागारं सुहृधान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणानृणाम् शरीरारोग्यमैश्वर्य मरिपक्षक्षयसुखं देवी त्वदृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां देवदेवो हरिपीता त्वयैतद्विघ्नानाचाम्ब जगद्व्याप्तं चराचरम् माना कोशा तथा कोष्टं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथा सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्येन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्या संत्यक्ता ये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वरैश्च युज्यन्ते पुरुषा निर्गुणापि सश्लाघ्या सगुणीधन
सशूरः स च विक्रांतः यस्त्वया देवि वीक्षितः सत्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः परान्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवी पद्माक्षी मास्मांस्त्याक्षि कदाचन पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेपित्तं सुस्थिरत्वं च राजस्य संग्राम विजयादिकं स्वस्तोत्र पाठ श्रवण कर्तॄणां भुक्ति मुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेच्च शृणुयान्नरः इत्याग्निपुराणे श्रीस्तोत्रम् श्रीस्तोत्रम् अग्निपुराणान्तर्गतम् पुष्कर उवाच राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुति कृता तथा राजन् जयार्थं स्तुतिमाचरेत् इन्द्र उवाच नमस्ते सर्वलोकानां जननीमप्ति समभवाम् श्रियमुन्निन्द्रपपदाक्षीं विष्णुवक्षस्थलस्थिताम् त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्यारात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवित्वं विमुक्तिफलदायिनी आन्वीक्षिकीत्रयीवार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतदेवि पूरितम् का त्वान्यात्वा मृते देवि सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगी चिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथागारं सुहृधान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणानृणाम् शरीरारोग्यमैश्वर्य मरिपक्षक्षयः सुखम् देवी त्वदृष्टि दृष्टानां पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां
जगद्विघ्नानाचाम्ब जगद्व्याप्तं चराचरम् माना कोशा तथा कोष्टं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथा सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्येन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्या संत्यक्ता ये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वरैश्च युज्यन्ते पुरुषानिर्गुणापि सश्लाघ्या सगुणी धन्यः सकुलीनः सबुद्धिमान् सशूरः स च विक्रान्तः यस्त्वया देवि वीक्षितः सत्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः परान्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवी पद्माक्षी मास्मां स्थ्याक्षि कदाचन पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेपित्तं सुस्थिरत्वं च राजस्य संग्रामविजयादिकम् स्वस्तोत्रपाठश्रवणकर्तॄणां भुक्तिमुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेच्च शृणुयान्नरः इत्याग्निपुराणे श्रीस्तोत्रम् श्रीस्तोत्रम् अग्निपुराणान्तर्गतम् पुष्कर उवाच राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुति कृता तथा राजन् जयार्थं स्तुतिमाचरेत् इन्द्र उवाच नमस्ते सर्वलोकानां जननीमप्ति समभवां श्रियमुन्निन्द्रपपदाक्षीं विष्णुवक्षस्थलस्थितां त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्यारात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभनी आत्मविद्या च देवित्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता
त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतदेवि पूरितम् कात्वान्यात्वामृते देवि सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगी चिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथागारं सुहृधान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणानृणाम् शरीरारोग्यमैश्वर्य मरिपक्षक्षयसुखम् देवी त्वदृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां देवदेवो हरिपीता त्वयैतद्विघ्नानाचाम्ब जगद्व्याप्तं चराचरम् माना कोशा तथा कोष्टं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथा सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून्मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्येन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्याः सन्त्यक्ताये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वरैश्च युज्यन्ते पुरुषानिर्गुणापि सश्लाघ्या सगुणी धन्यः सकुलीनः सबुद्धिमान् सशूरः स च विक्रान्तः यस्त्वया देवि वीक्षितः सत्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः परान्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवी पद्माक्षी मास्मांस्त्याक्षि कदाचन पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेपित्तं सुस्थिरत्वं च राजस्य संग्रामविजयादिकम् स्वस्तोत्रपाठश्रवणकर्तॄणां भुक्तिमुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेच्छ शृणुयान्नरः
इत्याग्निपुराणे श्रीस्तोत्रम्। श्रीस्तोत्रम् अग्निपुराणान्तर्गतम्। पुष्कर उवाच, राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुति कृता तथा राजन् जयार्थं स्तुतिमाचरेत्। इन्द्र उवाच, नमस्ते सर्वलोकानां जननी मप्ति समभवां श्रियमुन्निन्द्रपपदाक्षिं विष्णुवक्षस्थलस्थितां त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञ विद्या महाविद्या गुह्य विद्या च शोभनी आत्मविद्या च देवित्वं विमुक्ति फलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतदेवि पूरितम् का त्वान्यात्वा मृते देवि सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगी चिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथागारं सुहृधान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणानृणाम् शरीरारोग्यमैश्वर्य मरिपक्षक्षयसुखं देवी त्वदृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां देवदेवो हरिपीता त्वयैतद्विघ्नानाचाम्ब जगद्व्याप्तं चराचरम् मानाः कोशाः तथा कोष्ठं मा गृहं मा परिच्छदं मा शरीरं कळत्रं च त्यजेथा सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून्मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्येन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्याः संत्यक्ताये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वरैश्च युज्यन्ते पुरुषानिर्गुणैः।
श्लाघ्या सगुणी धन्य सकुलीन सबुद्धिमान सशूर सच विक्रांता यस्त्वया देवी वीक्षितः सत्यो वैगुण्य मायान्ति शीलाद्या सकला गुणाः परान्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवी पद्माक्षी मास्मांस्त्याक्षी कदाचन पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेपित्तं सुस्थिरत्वं च राजस्य संग्राम विजयादिकं स्वस्तोत्र पाठ श्रवण कर्तॄणां भुक्ति मुक्तिदं श्री स्तोत्रं सततं तस्मात् पठेच्च शृणुयान्नरः इत्याग्निपुराणे श्री स्तोत्रम् श्री स्तोत्रम् अग्निपुराणान्तर्गतम् पुष्कर उवाच राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुराश्रियः स्तुति कृता तथा राजन् जयार्थं स्तुतिमाचरेत् इंद्र उवाच नमस्ते सर्वलोकानां जननी मप्तिसमभवां श्रियमुन्निन्द्रपपदाक्षीं विष्णुवक्षस्थलस्थितां त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभनी आत्मविद्या च देवित्वं विमुक्तिफलदायिनी आन्वीक्षिकीत्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतदेवि पूरितम् का त्वान्या त्वामृते देवि सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगी चिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथागारं सुहृधान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणानृणां शरीरारोग्यमैश्वर्य मरिपक्षक्षयसुखम् देवी त्वदृष्टिदृष्टानां
पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां देवदेवो हरि पिता त्वयैतद्विघ्नानाचाम्ब जगद्व्याप्तं चराचरम् माना कोशा तथा कोष्टम् मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेथा सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून् मा विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्येन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्याः संत्यक्ताये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वरैश्च युज्यन्ते पुरुषा निर्गुणापि सश्लाघ्या सगुणी धन्यः सकुलीनः सबुद्धिमान् सशूरः स च विक्रान्तः यस्त्वया देवि वीक्षितः सत्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः परान्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवी पद्माक्षी मास्मांस्त्याक्षी कदाचन पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेपित्तं सुस्थिरत्वं च राजस्य संग्रामविजयादिकम् स्वस्तोत्रपाठश्रवणकर्तॄणां भुक्तिमुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेच्च शृणुयान्नरः इत्याग्निपुराणे श्रीस्तोत्रम् श्रीस्तोत्रम् अग्निपुराणान्तर्गतम् पुष्कर उवाच राज्यलक्ष्मीस्थिरत्वाय यथेन्द्रेण पुराश्रियः स्तुति कृता तथा राजन् जयार्थं स्तुतिमाचरेत् इन्द्र उवाच नमस्ते सर्वलोकानां जननीमप्ति समभवां श्रियमुन्निन्द्रपपदाक्षीं विष्णुवक्षस्थलस्थितां त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्यारात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभनी
आत्मविद्या च देवित्वं विमुक्तिफलदायिनी आन्वीक्षिकीत्रयीवार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतदेवि पूरितम् कात्वान्यात्वामृते देवि सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगिचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथागारं सुहृधान्यधनादिकं भवत् त्येतन्महाभागे नित्यं त्वद्वीक्षणानृणाम् शरीरारोग्यमैश्वर्य मरिपक्षक्षयसुखं देवी त्वदृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां देवदेवो हरिपीता त्वयैतद्विघ्नानाचाम्ब जगद्व्याप्तं चराचरम् मानाः कोशाः तथा कोष्टम् मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथा सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्येन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्याः संत्यक्ता ये त्वयामले त्वयावलोकिताः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वरैश्च युज्यन्ते पुरुषा निर्गुणापि सश्लाघ्या सगुणी धन्यः सकुलीनः सबुद्धिमान् सशूरः स च विक्रान्तः यस्त्वया देवि वीक्षितः सत्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः परान्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवी पद्माक्षी मास्मांस्त्याक्षिः कदाचन पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेपित्तं सुस्थिरत्वं च राजस्य संग्राम विजयादिकं
स्वस्तोत्र पाठ श्रवण कर्तॄणां भुक्ति मुक्तिदं श्री स्तोत्रं सततं तस्मात् पठेच्च शृणुयान्नरः इत्याग्निपुराणे श्री स्तोत्रम्। श्री स्तोत्रम् अग्निपुराणान्तर्गतम्। पुष्कर उवाच राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुति कृता तथा राजन् जयार्थं स्तुतिमाचरेत्। इंद्र उवाच नमस्ते सर्वलोकानां जननी मुक्ति समभवाम् श्रियमुन्निन्द्रपपदाक्षिं विष्णुवक्षस्थलस्थिताम् त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी संध्यारात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवित्वं विमुक्तिफलदायिनी आन्वीक्षिकीत्रयीवार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतदेवि पूरितम् का त्वान्यात्वा मृते देवि सर्वयज्ञमयं वपुः अध्यास्ते देवदेवस्य योगी चिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथागारं सुहृधान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणानृणां शरीरारोग्यमैश्वर्य मरिपक्षक्षयसुखम् देवी त्वदृष्टिदृष्टानां पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां देवदेवो हरिपीता त्वयैतद्विघ्नानाचाम्ब जगद्व्याप्तं चराचरम् माना कोशा तथा कोष्टं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथा सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून् मा विभूषणं त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्येन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्याः सन्त्यक्ता
ताये त्वयामले त्वयावलोकितः सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वरैश्च युज्यन्ते पुरुषानिर्गुणापि सश्लाघ्या सगुणी धन्यः सकुलीनः सबुद्धिमान् सशूरः स च विक्रान्तः यस्त्वया देवि वीक्षितः सत्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः परान्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवी पद्माक्षी मास्मांस्त्याक्षि कदाचन पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेपित्तं सुस्थिरत्वं च राजस्य संग्रामविजयादिकम् स्वस्तोत्रपाठश्रवणकर्तॄणां भुक्तिमुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेच्च शृणुयान्नरः इत्याग्निपुराणे श्रीस्तोत्रम् श्रीस्तोत्रम् अग्निपुराणान्तर्गतम् पुष्कर उवाच राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुति कृता तथा राजन् जयार्थं स्तुतिमाचरेत् इन्द्र उवाच नमस्ते सर्वलोकानां जननी मप्ति समभवां श्रियमुन्निन्द्रपपदाक्षीं विष्णुवक्षस्थलस्थितां त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्यारात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवित्वं विमुक्तिफलदायिनी आन्वीक्षिकीत्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयैतदेवि पूरितम् का त्वान्यात्वा मृते देवि सर्वयज्ञमयम् वपुः अध्यास्ते देवदेवस्य योगिचिन्त्यं गदाभृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेधितम् दाराः पुत्रास्तथागारं सुहृधान्यधनादिकं भवत्येव
तन्महाभागे नित्यं त्वद्वीक्षणानृणां शरीरारोग्यमैश्वर्य मरिपक्षक्षयसुखं देवी त्वदृष्टि दृष्टानां पुरुषाणां न दुर्लभम् त्वं माता सर्वलोकानां देवदेवो हरिपीता त्वयैतद्विघ्नानाचाम्ब जगद्व्याप्तं चराचरम् माना कोशा तथा कोष्टं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथा सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून् मा विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्येन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्याः संत्यक्ता ये त्वयामले त्वयावलोकितास् सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वरैश्च युज्यन्ते पुरुषानिर्गुणापि सश्लाघ्या सगुणी धन्यः सकुलीनः सबुद्धिमान् सशूरः स च विक्रान्तः यस्त्वया देवि वीक्षितः सत्यो वैगुण्यमायान्ति शीलाद्याः सकला गुणाः परान्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवी पद्माक्षी मास्मां स्थ्याक्षि कदाचन पुष्कर उवाच एवं स्तुता ददौ श्रीश्च वरमिन्द्राय चेपित्तं सुस्थिरत्वं च राजस्य संग्रामविजयादिकम् स्वस्तोत्र पाठश्रवणकर्तॄणां भुक्तिमुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेच्च शृणुयान्नरः इत्याग्निपुराणे श्रीस्तोत्रम्।